अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे आदौ प्रमुखाः वार्ताः। पश्चिमेशिया क्षेत्रे जायमाने संघर्षक्रमे प्रशासनस्य महनीयः निर्णयः। अद्य प्रभृति पेट्रोल डीजल जेट फ्यूल इत्येतेषां शिलातैलानां निर्यातः स्यात् महार्घतायुतः। देशे नैव भविष्यति पेट्रोलियम इत्येतदुत्पादानाम् अल्पता। भारतस्य आध्यक्षे अद्य प्रभृति बिम्स्टेक इत्येतस्य सुरक्षा शिखरसम्मेलनस्य समारम्भः। राष्ट्रीय सुरक्षा परामर्शदः अजीत डोभालः कुर्यात् एतदध्यक्षताम्। आतङ्कवादान्तर्जालसुरक्षादिकं समेत्य महत्त्वपूर्णविषयेषु भवेद् अत्र चर्चा। रेलयात्रिभ्यः सुखावहा वार्ता। IRCTC इत्येतस्य नवं बीटा इति अध्यन्तर्जालपटलम् उद्घाटितम् अभवत्। अधुना द्रुतगत्या आरक्षिता भवेत् रेलयानचटिका। कैप्चा इत्येतस्य समस्या साम्प्रतं स्यात् दूरीभूता। पुरीनगर्यां विश्वप्रसिद्धा रथयात्रा अद्य प्रभृति। तीव्रवृष्टिमध्ये प्रभूतसंख्यायां श्रद्धालवः तत्र सम्प्राप्ताः। अहमदाबादनगरस्य जगन्नाथमन्दिरे जाते पूजनानुष्ठाने सम्मिलितः जातः तावत् अमित शाहः। संयुक्तराज्य अमेरिकादेशेन ईरानदेशे विहितं पुनरपि आक्रमणम्। आक्रमणे सैन्यस्थलानि विनष्टानि। ईरानदेशेन तावत् प्रत्युत्तरे बहरीन, कुवैत, जॉर्डन इत्येतेषु देशेषु संयुक्तराज्यामेरिकीयाश्रयेषु विहितम् आक्रमणम्। अथ लियोनेल मेसी इत्येतस्य भव्यप्रदर्शनेन जातः इंग्लैंड दलस्य पराजयः। अन्तिमे 7 निमेषात्मके स्पर्धासमये 1-विरुध्य गोलाङ्कद्वयम् अन्ततः समर्ज्य अर्जेंटीना दलं सततं द्वितीयवारं फुटबॉल वर्ल्ड कप इत्येतस्याः प्रतियोगितायाः निर्णायकस्पर्धार्थं स्वस्थानं सुनिश्चितवत्। स्पेन दलविरुद्धं स्यात् साम्प्रतं तदीयसामुख्यम्। साम्प्रतं वार्ताः विस्तृतीकृताः। पश्चिमेशिया क्षेत्रे जायमाने संघर्षक्रमे प्रशासनस्य महनीयः निर्णयः जातः अस्ति। अद्य प्रभृति तावत् पेट्रोल डीजल जेट फ्यूल इत्येतेषां शिलातैलानां निर्यातः महार्घतायुतः भवेत्। देशे तावत् न कथमपि पेट्रोलियम इत्येतदुत्पादानाम् अल्पता इति तावत् एतेन निर्णयेन एवं विनिर्णीतं जातमस्ति। भारतस्य आध्यक्षे अद्य प्रभृति बिम्स्टेक इत्येतस्य सुरक्षा शिखरसम्मेलनस्य समारम्भः भवेत्। राष्ट्रीय सुरक्षा परामर्शदः अजीत डोभालः अत्र अध्यक्षतामपि कुर्यात्। आतङ्कवादान्तर्जालसुरक्षादिकं समेत्य अन्येषु अपि महत्त्वपूर्णेषु विषयेषु अत्र विशेषतः चर्चा समनुष्ठानं भवेत्। रेलयात्रिभ्यः सुखावहा वार्ता अस्ति। IRCTC इत्येतस्य नवं बीटा इति अध्यन्तर्जालपटलम् उद्घाटितं जातमस्ति। अधुना द्रुतगत्या रेलयानचटिका आरक्षिता भवेत्। वस्तुतः कैप्चा इत्येतस्य समस्या अपि साम्प्रतम् एतदध्यन्तर्जालपटले तावत् न भविष्यति। केन्द्रीय मंत्रिमंडलेन ह्यः 7 संख्याकाः परियोजनाः अभिस्वीकृताः, यत्र देशे सेमीकंडक्टर चिप इत्येतन्निर्माणाय अपि विशिष्टा परियोजना अंतर्हिता अस्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां केन्द्रीय मंत्रिमंडलीये उपवेशने तावत् सर्वाः अपि परियोजनाः अभिस्वीकृताः इति विशेषः। प्रधानमंत्री श्री नरेंद्र मोदी जी की अध्यक्षता में कैबिनेट में और CCA में जो 7 बड़े फैसले लिए गए। पहले 2 फैसले बनारस में, काशी में बहुत एक नए तरीके से इंफ्रास्ट्रक्चर का डेवलपमेंट करने का प्रोग्राम है। तीसरे और चौथे सेमीकंडक्टर 2.0 सेमीकॉन 2.0 मिशन का अप्रूवल हुआ आज।
और चौथा फैसला है मोबाइल फोन मैन्युफैक्चरिंग स्कीम का अप्रूवल हुआ। पांचवा है यूरिया में भारत कैसे आत्मनिर्भर बने, उसके लिए नेशनल इन्वेस्टमेंट पॉलिसी फॉर यूरिया, ये अप्रूव हुआ आज। छठे और सातवें दोनों रेलवे के अपग्रेडेशन के प्रोग्राम है, डबलिंग के और फोर्थ लाइन के। अहमदाबाद विमान दुर्घटनायाः अन्वेषणपरं प्रतिवेदनम् एतस्मिन् वर्षे अक्टोबर् मासं यावत् सर्वथा सज्जं भवितुमर्हति। विमानदुर्घटनान्वेषणाभिकरणम् उच्चतमन्यायालयं तावत् एतस्मिन् विषये विशेषतः सूचितवत्। AAIB इत्येतेन अभिकरणेन एयर इंडिया इत्येतस्य विमानसमवायस्य AI-171 इत्येतद् विमानसम्बद्धायाः दुर्घटनायाः न्यायिकान्वेषणपरां याचिकां विरुध्य उच्चतमन्यायालये एषा सूचना दत्ता अस्ति। AAIB इत्येतेन वस्तुतः स्वप्रपत्रे उक्तं यत् शिकागो सम्मेलनं 24+2000 भारतीय वायुयानाधिनियमः 25+2000 विमाननियमः च स्पष्टतया अन्वेषणस्य अधिकारं सम्बद्धाभिकरणार्थमेव समर्पयन्ति। अपरत्र स्वतन्त्रतान्वेषणस्य याचना स्थापितनियमानां विरोधिनी इत्यपि तेन विशेषतः उक्तम्। ध्यानास्पदमस्ति यत् अहमदाबादनगरात् लण्डननगरं प्रति तदा गच्छति बोइंग 787 ड्रीमलाइनर इत्याख्ये विमाने जातात् दुर्घटनावशात् एकं जनं विहाय अन्ये सर्वे 41+200 संख्याकाः जनाः मृताः जाताः आसन् इति। उच्चतमन्यायालयेन केन्द्रीय माध्यमिक शिक्षामण्डलस्य आङ्किकीयोत्तरपुस्तिकायाः परीक्षणव्यवस्था विषयपरे छात्रसमस्या प्रकरणे चिन्ता प्रकटिता अस्ति। उच्चतमन्यायालयेन एतस्मिन् सन्दर्भे उक्तं यत् एतस्यां व्यवस्थायां छात्राः निरन्तरं समस्याः सम्मुखीकुर्वन्ति। छात्रेषु बहुनैराश्यम्, उत्साहशून्यता च दृश्यते। मुख्य न्यायाधीशस्य सूर्यकान्तस्य नेतृत्वयुतेन पीठेन महान्यायाभिकर्ता तुषार मेहता इत्यसौ एतस्मिन् विषये विशेषसाहाय्यमाचरितुम् उक्तः। उच्चतमन्यायालयः अवदत् यत् प्रशासनम् एतत् प्रकरणं विरोधरूपेण कथमपि न गृह्णीयात् इति। न्यायालयः इच्छति यत् एतस्य विषयस्य स्थायि समाधानं भवेत्। तावत् महान्यायाभिकर्त्रा तुषार मेहता इत्येतेन न्यायालये सूचितं यत् याचिकायां येषां छात्राणाम् अङ्कतालिकासम्बद्धानि व्यक्तिगतप्रकरणानि सन्ति तेषां निराकरणं जातमस्ति। उत्तरपुस्तिका परीक्षणस्य दोषान् प्रशासनं गम्भीरतया स्वीकरोति। एतदर्थम् एस् राधा चौहान इत्येतस्याः अध्यक्षे समितिः अपि निर्मिता अस्ति, या सम्पूर्णव्यवस्थायाः समीक्षां कुर्यात् अथ च परिष्कारार्थं परामर्शान् अपि प्रयच्छेत्। ध्यातव्यमस्ति यत् अग्रिमे सप्ताहे एतस्य प्रकरणस्य वादश्रवणं सुनिश्चितम् अस्ति। नवदिल्लीस्थिते अखिल भारतीय आयुर्वेद संस्थाने राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ऐषमः त्रिदिवसीयं सौश्रुतम् इत्याख्यम् अन्तर्राष्ट्रीयसम्मेलनं समुद्घाटितवती। सुश्रुतजन्मजयन्तीम् उपलक्ष्य आयोजितः सम्मेलनविशेषः एषः श्वः यावत् प्रवर्तयिष्यते। तावदेतस्मिन् अवसरे राष्ट्रपतिपदासीना मुर्मुवर्या स्वसम्बोधनक्रमे निरूपितवती यद् वस्तुतः सुश्रुतविहिता शल्यचिकित्साप्रणाली जगतः प्राचीनतमसमग्रचिकित्साप्रणालीषु अन्यतमा अस्ति, यस्याः वैश्विकस्तरे विशेषसम्माननम् अस्ति इति सर्वतः सर्वैः च एवं स्वीक्रियते। ये विश्व की प्राचीनतम शल्य प्रणाली है। इसकी समग्र दृष्टि निर्विवाद है। यही कारण है कि विश्व में सुश्रुत के योगदान को विशेष सम्मान के साथ स्वीकारा गया है। देवियों और स्वजनों, आचार्य सुश्रुत अनेक जटिल एवं नवाचारपूर्ण शल्य क्रियाओं के प्रवर्तक के रूप में प्रसिद्ध है। मुझे बताया गया है कि उन्होंने अपने समय में प्लास्टिक सर्जरी, कैटरेक्ट सर्जरी, अर्बुद यानी ऑन्कोलॉजी तथा ENT संबंधी शल्य चिकित्सा जैसे अनेक क्षेत्रों में नई पद्धतियों का प्रवर्तक थे। राजस्थान विधानसभायाः 75 वर्षाणां सम्पूर्त्यवसरे आयोजितस्य अमृतमहोत्सवस्य भव्यम् उद्घाटनं ह्यः जातं। सञ्जाते औद्घाटनिके सत्रे लोकसभाध्यक्षः ओम बिरला इत्यसौ मुख्यातिथित्वेन उपस्थितः अभवत् इति विशेषः।
समारोहावधौ लोकतन्त्रस्य यात्रा, विधायि परम्पराः, विधानसभायाः आङ्किकीय परिवर्तनम् इत्येवं विधान् महत्त्वपूर्णविषयान् आश्रित्य तत्र चर्चा सञ्जाता। समारोहम् अभिसम्बोधयन् लोकसभाध्यक्षः ओम बिरला इत्यसौ संसदीय शिष्टाचारपराणां लोकतान्त्रिकमूल्यानां संरक्षणम् उद्दिश्य विशेषप्रयत्नः विधेयः इति सबलं प्रतिपादितवान्। तत्र असौ अवदत् यत् कश्चन अपि जनप्रतिनिधिः सदने कोलाहलमात्रं विधाय महान् नेता न भवति, प्रत्युत तदीयः वास्तविकपरिचयः तु सदने प्रदत्तैः अर्थपूर्णभाषणैः, रचनात्मकैः वादविवादैः च प्रकल्पितः भवति इति। हंगामा, प्रतिरोध, व्यवधान करने से कभी कोई नेता नहीं आता। आज जब हम पार्लियामेंट की पुरानी डिबेट देखते हैं, विधानसभा की डिबेट देते हैं, व्यक्ति यहां पर रहे न रहे, लेकिन इतिहास में उसकी डिबेट, उसकी चर्चा और संवाद लोग बरसों तक पढ़ते हैं। व्यक्ति जितना सुनेगा उतना ही अच्छा वक्तव्य देगा, जितना अध्ययन करेगा उतना ही अच्छा वक्तव्य देगा। इसलिए ये डिबेटें, ये चर्चा, ये संवाद इतिहास के पन्नों में हमेशा रहती है। तृणमूल कांग्रेस दलेन सम्बद्धः विधायकः, विशेषतः ममता बनर्जी समीपवर्ती इत्येवं स्वीकृतः च मदन मित्रा इत्यसौ स्वदलस्य एव एकस्मिन् भागे सर्वथा स्वीकृतस्य ऋतव्रत बनर्जी इत्येतस्य नेतृत्वे प्रवर्तमानं विपक्षिदलम् अङ्गीकृतवान्। कामरहाटी क्षेत्रस्य विधायकः मित्रा इत्यसौ तावदुक्तवान् यत् ममता बनर्जी नेतृत्वाधीनस्य तृणमूल कांग्रेस इत्येतस्य दलस्य सर्वाभ्यः राष्ट्रियराज्यसमितिभ्यः मया पूर्वत्र एव त्यागपत्रं प्रदत्तमस्ति इति। असौ एतदपि अवदत् यत् त्वरितप्रभावात् दलस्य मुख्यसचेतकपदादपि तेन त्यागपत्रं प्रदत्तमस्ति। तेन पत्रकारान् उद्दिश्य निगदितं यत् अहं कक्षं परिवर्तितवान् न तु गृहम् इति। तदनुसारेण अद्य अपि असौ तृणमूल कांग्रेस इत्येतस्य दलस्य एव अंशत्वेन अस्ति। वस्तुतः तत्सम्बद्धः एष घटनाक्रमः ममता बनर्जी नेतृत्वाधीनस्य तृणमूल कांग्रेस इत्येतस्य दलस्य कृते महान् आघातः इति प्रतिपाद्यमानमस्ति। ज्ञातव्यं यत् गतेषु मासेषु दलमेतत् अभूतपूर्वविरोधम् अनुभूतवत् इति। पुरीनगर्यां विश्वप्रसिद्धा रथयात्रा अद्य प्रभृति। तीव्रवृष्टिक्रमे प्रभूतसंख्यायां तत्र श्रद्धालवः सम्प्राप्ताः सन्ति। अहमदाबादनगरस्य जगन्नाथमन्दिरे जाते तावत् पूजनानुष्ठाने अमितशाहः अपि सम्मिलितः अभवत् इति विशेषः। लियोनेल् मेसी इत्येतस्य भव्यप्रदर्शनेन इंग्लैंड दलस्य पराजयः जातः। अन्तिमे सप्तनिमेषात्मके स्पर्धासमये एकं विरुध्य गोलाङ्कद्वयं समर्ज्य अर्जेंटीना दलं तावत् सततं द्वितीयवारं फुटबॉल वर्ल्ड कप इत्येतस्याः प्रतियोगितायाः निर्णायकस्पर्धार्थं स्वस्थानं सुनिश्चितवत्, यत्र स्पेन् दलविरुद्धं तदीयसामुख्यं भवेत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।